तिरुवादिरै तिरुनालि श्री स्तोत्रं पारायण कृपा समुद्रं सुमुखं त्रिनेत्रं जडाधरं पार्वती सदा शिवं रुद्रमनन्तरूपं चिदम्बरे संहृदि भावयामि वाचामतीतं पणिभूषणाङ्गं गणेशतातं धनहस्य मित्रम् कन्दर्पनासं कमलोद्पलाक्षं, चिदम्बरेशं हृदि भावयामि वन्द्यं रजदात्रीनाथं श्रीवामदेवं भवदुःखनासं रक्षाकरं राक्षसपीडितानां चिदम्बरेशं हृदि भावयामि देवादिदेवं जगदेकनाथं देवे समन्ध्यं शशिखण्डचूडं गौरीसमेतं कृतविघ्नदक्षं चिदम्बरे संहृदि भावयामि वेदान्तवेद्यं सुरवैरिविघ्नं शुभप्रदं भक्तिमदन्तराणाम् कालान्तकं श्रीकरुणाकटाक्षं चिदम्बरे संहृदि भावयामि हे हेमाद्रिचापं त्रिगुणात्मभावं गुहात्मजं व्याघ्रपुरीसमाध्यम् श्मशानवासं वृषवाहनस्थं चिदंबरे संहृदि भावयामि आद्यन्तशून्यं त्रिपुरारिमीशं नन्दि समुख्यस्तुत समस्तदेवैः परिपूजिताङ्घ्रिं चिदम्बरी संहृदि भावयामि तमेव भान्धं ह्यनुबाधि सर्वमनेकरूपं परमार्तमेकम् विना भवनासहेतुं चिदम्बरी भावयामि विश्वेश्वरं नित्यमनन्तमाद्यं त्रिलोचनं चन्द्रकलावतं सं पतिं पशूनां हृदि सन्निविष्णम् चिदम्बरे संहृदि भावयामि विश्वादिकं विष्णुमुकैरुपाच्यं त्रिलोचनं पञ्चमुखं प्रसन्नम् उमापतिं पापहरं प्रशान्तं चिदम्बरीसंहृदि भावयामि कर्पूरगात्रं कमनीयनेत्रं कंसारिमित्रं कमलेन्दुवक्त्रम् कन्दर्पगात्रं कमलेशमित्रं चिदम्बरेशं हृदि भावयामि विशालनेत्रं परिपूर्णगात्रं गौरीकलत्रं हरिदम्बरेशं कुबेरमित्रं जगदग् पवित्रं चिदम्बरेशं हृदि भावयामि कल्याणमूर्तिं कनगात्रिचापं कान्दासमाग्रान्दनिजार्ददेहम् कपर्दिनं कामपुरीं पुरारिं चिदम्बरीशं हृदि भावयामि कल्पान्तकालाहितसण्डनृत्तं समस्तवेदान्तवचो निगूढम् गिरिजासहायं हृदि भावयामि दिगम्बरं शङ्कसिताल्पहासं कपालिनं शूलिनमप्रये नागात्मजावक्त्रभयोजुसूर्यं चिदम्बरेशं हृदि भावयामि सदाशिवं सत्पुरुषैरनेकैसदा चितं सामशिरक्सुगीतम् वैयाग्रहसर्माम्बरमुग्रमीशं चिदम्बरेशं हृदि भावयामि चिदम्बरस्य तवनं पडीर्यक् सुपुमांस पुमांस धन्यः भोगान्नशेषाननुभूय भूय सायुज्यमप्येदि चिदम्बरस्य इति श्रीचिदम्बरेश्वरस्तोत्रम् सम्पूर्णम्